भयो गदेषु भयो दिव्यन्तरिक्षे भयो धाः पयस्पति प्रदिशः सन्तु मह्यं कामधेनु सुतपन्नं सरसजोषिकारकं मया स्नानं मया दत्तं गृहाण परमेश्वर मया स्नानन्ते तथा सुशोभनं मात्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं भारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात् तदि स्नानं माधुर्यदिकावनो परारिकं विष्णोर्सुसवाकिनः सुरभीमो मुखाकर्तृणायुं हितारिकः साङ्गाय सर्वसदा शिवाय नमः तदि स्नानं समर्पयामि ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवारसाश्विनाः शयताः शयताक्षुर्भ्यवसाय पशुपतये कर्णायामा अवरितारौद्रानभोरूपाः पाजन्याः घृतं घृतपावनः पिबतमसां वसां पावनः पिबतान्तरिक्षस्य हविरसिवाः समर्पयामि ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवालसाश्विनाः शयताः शयताक्षोर्णस्तयोताय पशुपतये कर्णायामा अवरितारौद्रानभोरूपाः भाजन्याः हरि ओं पंचदशः सरस्वती अभियन्ति सहस्रशः सरस्वती तु पंचधासो देशे भवसरितः पयोदधीकृतमश्चैव मधुशर्करायद्विदं पञ्चामृतं मया नीतं स्नानार्थं गृह्यताम् पञ्चामृतस्नानान्ते ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवालसाश्विनाः शयताः शयताक्षुर्भ्यवसाय कर्णायामा अवरितारौद्रानभोरूपाः पाजन्याः तदनन्तरं महाअभिषेकः हरिः ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः सभूमिगुं सर्वतस्पृत्वादशदशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यद्भाव्यं हुतामृतत्वशेषाणो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादश्याभिरन्ध्रिविद्विपादुर्वकुदैत्पुरुषः पादोसेह भवत्पुनः ततो विमन्यग्रामशासनानशने अभिभतो विराडजायत विराजो अधिपूरुषः सरातो अतिर्जतपशा भूमिमघो पुरः तस्मात् ज्ञात बहुतः संभृतं मृगराज्यं पशुराचक्रे वायव्यानारण्याः ग्राम्याश्च तस्मात् ज्ञात बहुतरिचः सामान्यतीरे छन्दागुधिरतीरे तस्मात् जायत तस्मात् स्वा अजायन्त्रे लोभयातः गावो हन्ये तस्मात् जाता अजावयः तं यजं वरहि गिरोक्षं गुरुवन्द्यातमगतः तेन देवा अयजन्त साध्यायिकैश्च देहदुर्गं व्यगदुर्गविधाव्यकल्पयन्नामुपं किमस्यासि किं बाहु किमुरुपादा
वाच्येति ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुकरसेन्द्रेशः प्रतिभाकुशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्चप्राणश्च मुखाग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षोर्धौ समवर्तताभ्यां भूर्दिशः श्रोत्रान्तः लोकान् देवाय यमतन्वता वसन्तो स्यासीदाचिङ्घ्रीम इन्द्रः शरद्भवेषु सन्वरितस्त्रिः सप्तसमिदः कृताः देवाय गजं तन्वाना अभजन् पुरुषं पशुं माजमेनरिणमयजं च देवास्तानि धर्माणि धर्मान्यासन्नामेहनागं महिमानः सजन्तैकपूर्वे साध्याः सन्तिदेवाः संप्रीतः विश्वकर्मणः समवर्तताग्रे तस्याभिगतरूपमेदं रस्यतीत्वमाधानके वेदाहमेतं मुरुगं महान्तमाद्यवर्णं तमसः परसारमेव विद्वानिमेति नाम्यः पन्थामियते जनाय प्रजापतिश्चरति गरे अन्तर्जायमानो बहुधा विजायते तस्योनिं परिपश्यन्ति धीरा तस्मिन् हरतृभुवनानि विश्वायो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मये चं ब्राह्मं जनयन्तो देवाग्रे तदुर्वन्नार्यदैवं ब्राह्मणो प्रियास्य देवा असन्वश्रेष्ठदेशमेष्ठपुण्यामहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनोऽभ्यात्तं मा विसन्निधानमुम् अधिकान सकलोकं अधिकान हरिः ओं शानो मृगवो न भीमो घना घनः क्षोभणश्चरिकणीनां मा सङ्क्रन्दनो निमिघ एकवीरः शतकुंसेना अदत्साकमिन्द्रः सङ्क्रन्दनेन निमिघेन विष्णुना विष्णुना तदिन्द्रेण जयत तथाद्वञ्जुरो नर इकुवस्तेन प्रश्नास्तरिकुभयैः सयुध इन्द्रो गणेन सघोषितेन्द्रोऽनुपामो प्रतिहिता विरस्ता बृहस्पतैर्वदीयारतेन मित्रा अपवादमानः प्रबन्धजयनाः प्रविणोजुधादयन् समागमे हरियारकानाम बलविजयाय सविनः प्रवीरः सहस्रात्मादि सहमानग्रहः अविवीरो अविसपासो जाजैत्रमिन्द्ररसमाधिकरो वज्रवाहुं जयन्तमरुणन्तमरुणन्तमयसाचिमं सजाता अनुवेदकविन्दरुणगामयो अनुसरोरकर्ममा अभिगोत्राणि सहसागाहमानोदयो वीरः शतमन्युरिन्द्रः विश्ववनः कृतनाकार्योऽस्माकं इन्द्र आसाम्येता बृहस्पतिप्रतिणायजः पुर एक सोमः देवसेनानां विभञ्जनीनां जयन्तीनां मरुतो यन्त्रब्रह्मा महामनसां पुनर्जवानां भोगदेवानां जयता
वदन्तु हरि ओम विक्राडे सौम्यं भवायुतयन पदावरुवन्मा पातजूतो योगरक्षियानापुपोथ पुल्ला विराजति भूयज्ञातने दसन्ने विशेषाय सूर्यम्मा येना पावकचक्षसा भुरञ्जन्तना अनुत्वं वरुणक्षसी दैत्यावतरि आगतगुणधीन सूर्यचरावतायकु समञ्जावेदं प्रकृतायं मे निष्करन् देवानां तन्त्रादूर्वथा विश्वदेवता परैतकुंस्वरविलम्बा प्रदेशेनं वृजनं दोहसे ध्रुविमाशुद्धयन्तमव्यासवदसे अयं मे रचोदयतिशितिरायोरजसोऽपिमाने ममपादं सङ्गमे स्वकृतशिशुनग्रामदेवेर्हन्ते चित्रन्देवानामुदगादनीकं दक्षिणस्याग्नेः आप्तार्यावाधवी अन्तरिक्षगो सूर्य आत्मा जगतसतुकच आन क्रीडाभिर्विदते अभिजाजुमानो वत्सदानो विश्वं जगद्विदे मलिकाय जगद्विदहन्नगा अविसूर्य सर्वं तदिन्द्रते वशे धरणि विश्वशरशतो ज्योतिषस्य विश्वमाभासिनो भासिनो जन्मा तस्यजीवनं नयमयः कौरवविदं संजगाय यदे यत्तहरितः सहस्राता पाकिवासतनुते शिवमेयत्न सत्यमद्राया सूर्योरूपं प्रणुते जोरुवस्ते अनन्तमगजुषद्राक्षसमन्तिकरितः सम्भवन्ति प्रणमासि सुजयपराजित महासि महसेशो महिमा वनस्पति जादैव महासि भटसूर्यशतसा महासि सहस्राग्रादे महासि वन्नादे महासूर्यः पुरोहितो विजुलोकार्धाभ्यं स्वाचाय प्रसिद्धजनयन्द्रस्य भक्तदा वसूनिगादे दनमानोजसा प्रतिदानं प्रयेदिमा अयादेवा उदिता सूर्यसनिगतुम् असः प्रतिदानि नवद्यात तन्नो मित्रो अरुणमाहन्तामदितिः सिन्धुः पृथिवी उद्यौः आकृशेन रजसा पतमानो निवेशयन्नाप्रदं वदञ्च हिरण्येन सवितारतेनादेवो याति भुवनानि प्रसन्ना हरि ओं नमः ओं भुवः ओं स्वः ओं ज्योतिर्मन्यवहुतो तदिवते नमः बाहुव्यामुदते नमः याते ऋतुशिवा तनूतघोरा पापकाशिनी तया संभाषन्तमया गिरिशन्ताविकाकशीः जामिगुं गिरिशन्तते विवक्षतमे शिवां गिरितां कुरुमाहि गुंसेः मुरुगं शिवेन वचसा त्वागिरिशाच्छा वदामसि यथा नः सर्वमिचितचमनोस्मना अजवो कदलिभोगाभिगमादेवो वेदतो अहिंसर्वाञ्चं वयं सर्वाञ्चराजुधामिनोधराजे त्वया स्वव असौ यसाम्रो अरुणमुदमगो सुमङ्गलः ये चैन गुरुद्रा अभितो दिक्षुषुताः सहस्रशो भैघाकुमेन धीमहि असौ यो वस्तपतिरीयो विलोहितः उदैनं गोपा अतिशन् प्रतिशन् मृदहायः सदृशो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेरुके अलोये शिशुमानो हन्तेभ्यो वरं नमः प्रणमुच धर्मसमुभयो रात्रौ ज्ञानायाश्चे हसरिकवः परनामा भगवोपमा विजन्धनो कपिलो विशल्यो बाणवा उद अनेशं ऋषया इव आउरस्य विहङ्गले जाते हेतुर्येतुमसे बहूवते धनुमतया स्मानशुषक्षाया अधिमया परितयन्वरते हेतुर्भानकुविशुलः अधोयहिंसवाय अस्मन्नदे ब्रह्मा अवदजा दर्शगुं सहस्राक्षते दिशिल्यशल्यानां मुखाशिशूनः सुमना भवनमस्तायुधाय नातताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां त्वमधन्वने मानो महन्तमुतमानो अर्वतं मानचन्दवतमानो चतम्मा मानो महीः विदरं मोदमातरं मानः प्रियासन्वोरुतरीरिकः मानसो केतनये मान आयुगे मानो भुमानो अश्वेपुरीरिकः मानो वीरान्तभामिनो परिहवन्नः सदविद्वाहवामहे नमो हिरण्यबाहवे श्रीनामेति शान्तपतये नमो नमो विचेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः श्रीञ्जराय धीमते पतीनां पतये नमो नमो हरिकेशाय वीरे पुष्टानां पतये नमो नमो भकुशाय व्याधिने
पतये वृक्षाणां पतये नमो नमो भवन्तये कार्यस्काय कदीनां पतये नमो नमो भक्तिदेवानिधाय कक्षाणां पतये नमो नमः उचे भोगाय कन्दयति भक्तीनां पतये नमो नमः कृष्णाय दया धावते सत्वनां पतये नमो नमः सहमानाय त्यागिनः आप्यादिनीनां पतये नमो नमो निघक्रिणे ककुलाय श्रीनामस्तु पुष्पाणि सौमनस्य वस्तु हरिः ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु एतन्मन्त्र पुष्पाञ्जलि नमस्काराञ्च समर्पयामि तदनन्तरं पुनः पुष्पाञ्जलिम् आदाय ब्रह्मामुरारे श्रीपुरान्तकारे भानु सदेवो मृदुलो बुधश्च गुरुशुक्रार्थमिराहुकेतु सर्वे ग्रहाशान्तिकरा भवन्तु आयुश्च वित्तं च तथा सुखं च धर्मार्थलाभौ बहुप्रदां च शत्रुक्षयं राजसूपूज्यतां च ततः श्रीशालिग्राम पूजनं हरि ओम सहस्रशीर्षा मुरुगा सहस्राक्षः सहस्रपाद तपोविमुं सर्वदुर्वातचितशाङ्कुलं पूर्वके वेदगुन्दमं यदूतं यजभाव्यं उपानितस्वमेघानो यतन्नेनातिरोहति एतावान् महिमानो जायाञ्च पूरुगः पादो दृष्ट्वा भूतानि त्रिपादजामृतं त्रिपादयोदपादे समर्पयामि हस्तयोरर्घ्यं त्रिपादूर्ध्वपुरैः पादो देहा भवत्पुनः हतोऽपि भङ्गरामदाशनानशने अभिर्घ्यं समर्पयामि ततः आचमनीयं ततो विराडजाय विराजो अधिपूरुगः प्रजातो अचरितनस्वजा भूमिमतो पुरः आचमनीयं जलं समर्पयामि सहस्रानीयं जलं शुद्धबालाः सर्वशुद्धबालो मणिबालताश्रियाः नयतः नयताक्षुरुद्राय पशुपतये करणाय मा अवलिकारौद्रानभो रूपाः पाजन्याः इति शुद्धोदकस्नानं समर्पयामि ततः पयः स्नानं मा पयः त्रिदिव्यां पयो गणेशो पयो दिव्यं तैके पयोधाः पयस्वतिः प्रतिशः सन्तु मह्यं पयास्नानं समर्पयामि पयास्नानान्ते ततः शुद्धोदकस्नानं मा शुद्धबालाः सर्वशुद्धबालो मणिबालसाश्विनाः शयतः शयताक्षुराय पशुपतये करणाय मा अवलितारौद्रानभो रूपाः पाजन्याः शुद्धोदकस्नानं मा शुद्धबालाः सर्वशुद्धबालो मणिबालसाश्विनाः शयतः शयताक्षुराय पशुपतये करणाय मा अवलितारौद्रानभो रूपाः पाजन्याः विक्रावणो अकारिकं विष्णो
सरस्वत्याः सरस्वतीमपि यन्ति सरस्वतः सरस्वती तु पञ्चधासो देशे भवसरितः वयोदधीकृतमश्चैव मधुशशर्कायघ्नितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्णामि पञ्चामृतस्नानं समर्पयामि ततः शुद्धबालाः सर्वशुद्धबालो मणिलालश्विनाः जयराय पशुपतये कर्णाय अवतारौद्रानभूरूपाः पार्जन्याः महा अभिषेकः सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्कृत्वात् त्रिशतशाङ्कुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं वा